भगवते वासुदेवाय। मैत्रेय उवाच निशम्यात्मभुवा गीतं कारणं शङ्कयोज्झिताः। ततः सर्वेऽन्यवर्तन्त त्रिदिवाजदिवौकसः। दितिस्तु भर्तुरादेशादपत्यपरिशङ्किनी। पूर्णे वर्षशते साध्वे पुत्रौ प्रसुषुवे यमौ। उत्पाता बहवस्तत्र निपेतुर्जायमानयोः। दिवि भुव्यन्तरिक्षे च लोकस्योरुभयावहाः। सहाचला भुवश्चेलुर्दिशः सर्वाः प्रज्वलुः। सोल्काश्चाशनयः पेतुः केतवश्चार्तिहेतवः। ववौ वायुः सुदुस्पर्शः फूत्कारानीरयन्मुहुः। उन्मूलयन्नगपतीन्वात्यानीको रजोध्वजः। उद्धसत्तडिदम्भोदघटयानष्टभागणे। व्योम्नि प्रविष्टतमसा न स्म व्यादृश्यते पदम्। चुक्रोशविमनावार्धिरुदूर्मिः क्षुभितोदरः। सोदपानाश्च सरितश्चुक्षुभुः शुष्कपङ्कजाः। मुहुः परिधयो भूवन् सराह्पोः शशिसूर्ययोः। निर्घाता रथनिर्ह्रादा विवरेभ्यः प्रजज्ञिरे। अन्तर्ग्रामेषु मुखतो वमन्त्यो वह्निमुल्बणम्। सृगालोलोकटङ्कारैः प्रणेदुरशिवं शिवाः। सङ्गीतवद्रोदनवदुन्नमय्य शिरोधरा। व्यमुञ्चन् विविधा वाचो ग्रामसिंहास्ततस्ततः। खराश्च कर्कशैः क्षत्तः खुरैर्घ्नन्तो धरातलम्। खार्काररभसा मत्ताः पर्यधावन्वरोधशः। रुदन्तो रासभत्रस्ता नीडादुदपतन् खगाः। घोषेरण्ये च पशवः शकृन्मूत्रमकुर्वत। गावोऽत्र सन्नसृग्दोहास्तोयदाः पूयवर्षिणः। व्यरुदन् देवलिङ्गानि द्रुमाः पेतुर्विनानिलम्। ग्रहान् पुण्यतमानन्ये भगणांश्चापि दीपिताः। अतिचेरुर्वक्रगत्या युयुधुश्च परस्परम्। दृष्ट्वान्यांश्च महोत्पाता न तत्तत्त्वविदः प्रजाः। ब्रह्मपुत्रा नृते भीता मेनिरे विश्वसम्प्लवम्। तावादिदैत्यौ सहसा व्यज्यमानात्मपौरुषौ। ववृथा ते श्मसारेण कायेनाद्रिपती इव। दिविस्पृशौ हेमकिरीटकोटिभिर्निरुद्धकाष्ठौ स्फुरदङ्गदाभुजौ। गाङ्कम्पयन्तौ चरणैः पदे पदे कट्यासु काञ्च्यार्कमतीत्यतस्थतुः। प्रजापतिर्नाम तयोरकार्षीद्यः प्राक् स्वदेहाद्यमयोरजायत। तं वै हिरण्यकशिपुं विदुः प्रजायन्तं हिरण्याक्षमसूतसाग्रतः। चक्रे हिरण्यकशिपुर्दोर्भ्यां ब्रह्मवरेण च। वशे सपालान् लोकां स्त्रीनकुतो मृत्युरुद्धतः। हिरण्याक्षोऽनुजस्तस्य प्रियः प्रीतिकृदन्वहम्। गदापाणिर्दिवं यातो युयुत्सुरमृगजनृणम्। तं वीक्ष्य दुःसहजवं रणत्काञ्चननोपुरम्। वैजयन्त्यास्रजाजुष्टमं सन्न्यस्तमहागदम्। मनोवीर्यवरोत्सिक्तमसृण्यमकुतोभयम्। भीता निलिल्लिरे देवास्तार्क्ष्यत्रस्ता इवाहयः। स वै तिरोहितान् दृष्ट्वा महसा स्वेन दैत्यराट्। सेन्द्रान् देवगणान् क्षेबानपश्यन् व्यनदद्भृशम्। ततो निवृत्तः क्रीडिष्यन् गम्भीरं भीमनिस्वनम्। विजगाहे महासत्त्वो वार्धिं मत्त इव द्विपः। तस्मिन् प्रविष्टे वरुणस्य सैनिका यादोगणाः सन्नधियः ससाध्वसाः। अहन्यमाना अपि तस्य वर्चसा प्रदर्शिता दूरतरं प्रदुद्रुवुः। सवर्षपूगानुदधौ महाबलश्चरन्महोर्मेञ्छ्वसनेरितान्मुहुः। मौर्व्याभिजघ्ने गदया विभावरीमासे दिवांस्तातपुरीं प्रचेतसः।
तत्रोपलभ्यासुरलोकपालकं यादो गणानां वृषभं प्रचेतसं स्मयन् प्रलब्धुं प्रणिपत्य नीचवज्जगादमे देह्यधिराजसंयुगम् त्वं लोकपालोऽधिपतिर्बृहच्छ्रवा वीर्यापहो दुर्मदवीरमानिनाम् विजित्य लोकेऽखिलदैत्यदानवान् यद्राजसूयेन पुरायजत्प्रभो स एवमुत्सिक्तमदेन विद्विषा दृढं प्रलब्धो भगवानपां पतिः रोषं समुत्थं शमजन् स्वया धिया व्यवोचदङ्गोपशमं गता वयम् पश्यामि नान्यं पुरुषात् पुरातनाद्यः संयुगे त्वां रणमार्गकोविदम् आराधयिष्यत्यसुरर्षभे हितं मनस्विनो जङ्गृणते भवादृशाः तं वीरमारादभिपद्य विस्मयः शयिष्यसे वीरसजेष्वभिर्वृतः यस्त्वद्विधानामसतां प्रशान्तये रूपाणि धत्ते सदनुग्रहेच्छया इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे हिरण्याक्षदिग्विजये सप्तदशोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।